इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्यवार्ताः। जम्मूकश्मीरे विधानसभा निर्वाचनस्य तृतीयान्तिमचरणाय मतदानस्य समाप्तिः। सायं 5:00 65.48% मतदानं जातम्। हरियाणायां विधानसभा निर्वाचनाय प्रचाराभियानं तीव्रगत्या प्रचलति। प्रधानमन्त्री नरेन्द्रमोदी अद्य नवदिल्ल्यां जमैका देशीयेन समकक्षीयेण प्रधानमन्त्रिणा डॉ एंड्रू होलनेस इत्यनेन सह प्रतिनिधिमण्डलस्तरीयां वार्ताम् अकरोत्। उक्तवान् च भारत जमैका देशयोः व्यापारः निवेशः च वर्धमानो विद्यते। क्रिकेट क्रीडायां भारतेन बांग्लादेशस्य विरुद्धं द्वावपि क्रिकेट निकष स्पर्धा विजिता। अद्य अपराह्ने कानपुर नगरे द्वितीये निकष क्रीडायां भारतेन बांग्लादेशः 7 स्तोभैः पराजितः। अपि च पेरूदेशस्य लीमानगरे प्रचल्यमाणायाम् ISSF इति अन्ताराष्ट्रिय लक्ष्यभेद स्पर्धा संघस्य कनिष्ठ विश्व प्रतिस्पर्धायां पुरुषाणां स्पर्धायां भारतस्य पार्थ राकेश माने इत्यनेन 2 स्वर्णपदके समर्जिते। अथ वार्ताः विस्तरेण। जम्मूकश्मीरे विधानसभा निर्वाचनस्य तृतीयान्तिमचरणाय मतदानस्य समाप्तिः। सायं 5:00 65.48% मतदानं जातम्। सर्वेषु मतदानकेन्द्रेषु 20,000+ मतदानकर्मचारिणः नियुक्ताः सन्ति। कश्मीर संभागस्य 7 जनपदेषु बारामूला, कुपवाड़ा, बांदीपोरा इत्येतेषु जम्मू समभागस्य च जम्मू, उधमपुर, कठुआ, सांबा जनपदेषु 60,500 मतदानकेन्द्राणि विनिर्मितानि। एतस्मिन् चरणे 39,00,000 मतदातारः 15,400 प्रत्याशिनां भाग्यनिर्णयं करिष्यन्ति। ध्यातव्यमस्ति यत् प्रथमे चरणे 61%, द्वितीये चरणे च 58% यावत् मतदानं समंकितम्। हरियाणायां विधानसभा निर्वाचनाय प्रचाराभियानं तीव्रगत्या प्रचलति। राज्ये 90 विधानसभासनानां कृते मतदानं अक्टोबर मासस्य 5 दिनाङ्के भविष्यति। विभिन्न राजनीतिक दलानां नेतारः स्वदलस्य प्रत्याशिनां समर्थने बहुविध सभाः, पथप्रदर्शन्यः च आयोजयन्ति। फरीदाबादस्य समीपस्थस्य पलवल मण्डलस्य गदपुरी टोल प्लाजा इत्यत्र अद्य भारतीय जनता पार्टीति दलस्य वरिष्ठः नेता प्रधानमन्त्री च नरेन्द्रमोदी नैर्वाचनिक जनसभां सम्बोधयिष्यति। जम्मूकश्मीर हरियाणा राज्ययोः विधानसभा निर्वाचनस्य मतगणना अस्मिन् मासे 8 दिनाङ्के भविष्यति। प्रधानमन्त्री नरेन्द्रमोदी अद्य नवदिल्ल्यां जमैका देशीयेन समकक्षेण प्रधानमन्त्रिणा डॉ एंड्रू होलनेस इत्यनेन सह प्रतिनिधिमण्डलस्तरीयां वार्ताम् अकरोत्। एतस्यां वार्तायां भारत जमैका देशयोः मध्ये आंकिकीय अन्तासंरचना, सांस्कृतिक आदान प्रदान, क्रीडाक्षेत्रे सहकार्यादि क्षेत्राणां सहमतिपत्राणां आदान प्रदानं जातम्। ततः पश्चात् संयुक्त वार्ताहर चर्चायां प्रधानमन्त्री श्रीमोदी विश्वासं प्रकटितवान् यत् जमैका देशस्य प्रधानमन्त्रिणः एषा यात्रा द्विपक्षीय सम्बन्धेभ्यः अपि च समग्र कैरेबियन क्षेत्राणां सम्बन्धेभ्यः च नूतनाम् ऊर्जां दास्यति। भारत और जमैका के संबंध हमारा साझा इतिहास, साझा लोकतांत्रिक मूल्य और मजबूत पीपल टू पीपल टाइज पर आधारित है। 4 C's हमारे संबंधों को अंकित करते हैं: कल्चर, क्रिकेट, कॉमनवेल्थ और कैरिकॉम। आज की बैठक में हमने सभी क्षेत्रों में अपना सहयोग सुदृढ़ करने पर विचार किया और कई नए इनिशिएटिव्स की पहचान की। प्रधानमन्त्री श्रीमोदी उक्तवान् भारत जमैका देशयोः व्यापारः निवेशः च वर्धमानो विद्यते। असौ अवदत् यत् भारतं जमैका देशः विकासयात्रायां सर्वदैव विश्वसनीयः, प्रतिबद्धः च विकासस्य सहभागी अस्ति। सः अग्रे अवदत् यत् भारतं जमैका देशेन सह प्रौद्योगिक सार्वजनिक संरचना, लघुद्योग, जैवेन्धन, नवाचार, स्वास्थ्य, शिक्षा, कृषि इत्यादिषु क्षेत्रेषु स्वानुभवं विनिमय
कर्तुं सज्जमस्ति। आईटेक तथा आईसीसीआर स्कॉलरशिप के माध्यम से हमने जमैका के लोगों के स्किल डेवलपमेंट और कैपेसिटी बिल्डिंग में योगदान दिया है। डिजिटल पब्लिक इंफ्रास्ट्रक्चर, लघु उद्योग, बायोफ्यूल, इनोवेशन, हेल्थ, एजुकेशन, एग्रीकल्चर जैसे क्षेत्रों में हम अपना अनुभव जमैका के साथ साझा करने के लिए तैयार हैं। संघटितापराध, मादक द्रव्य व्यापार, आतंकवाद विषयान् प्रवदता प्रधानमन्त्रिणा उक्तं यत् एतानि सामान्य समाह्वानानि सन्ति। उभौ अपि मिलित्वा एतेषाम् आह्वानानां सम्मुखीकर्तुं सहमतौ जातौ। श्रीमोदी अवदत् यत् वैश्विक शान्तिं स्थिरतां च सुनिश्चित्य उभौ पक्षौ स्वप्रयत्नान् सततं करिष्यतः। प्रधानमन्त्रिणा मोदिना सूचितं यत् भारत प्रशासनेन नवदिल्ल्यां जमैका उच्चायोगस्य सम्मुखे स्थितस्य मार्गस्य नाम जमैका मार्ग इति कर्तुं निर्णयः स्वीकृतः। सः अवदत् यत् भारतं जमैकादेशः च विशाल समुद्रेभ्यः पृथक् भवितुं शक्नुतः, परञ्च अस्माकं जनाः, अस्माकं संस्कृतिः, अस्माकम् इतिहासः च परस्पर सम्बद्धः अस्ति। जमैका देशस्य प्रधानमन्त्री स्वसम्बोधने अवदत् यत् अधुना प्रायः शताब्दद्वयं यावत् भारतीयाः जमैका देशे स्वीयोपस्थितिं सुनिश्चितं कुर्वन्तः, येन जमैका देशस्य विभिन्न क्षेत्राणां विकासे योगदानम् अभवत्। ततः पूर्वं जमैका देशस्य प्रधानमन्त्री राजघट्टे राष्ट्रपित्रे महात्मा गान्धिने श्रद्धाञ्जलिम् अयच्छत्। डॉ होल्नेस इत्ययं भारतस्य चतुर्दिवसीय आधिकारिक यात्रायां ह्यः नवदिल्ल्यां प्रत्यागतः अस्ति। डॉ होल्नेस इत्यस्य भारतस्य एषा प्रथमा यात्रा एव। स्वयात्रावधौ जमैका देशस्य प्रधानमन्त्री उपराष्ट्रपति राष्ट्रपतिभ्यां च सह अपि मेलनं करिष्यति। सः श्वः काशीमपि गमिष्यति। प्रियाः श्रोताः, केन्द्रीय वित्तमन्त्री निर्मला सीतारामणः प्रोक्तवती यत् जनधन योजनायाः कारणेन निर्धनानां लघु व्यापारिणां च कृते बैंक ऋणं प्राप्तुं सुगम्यं जातम्। सा अद्य ईटानगर क्रेडिट आउटरीच इति कार्यक्रमे विविध सर्वकारी योजनानां लाभार्थिभ्यः सम्बोधयन्ती आसीत्। श्रीमती सीतारामणः प्रकाशितवती यत् प्रधानमन्त्रिणा सुनिश्चितं यत् जनाः एताः योजनाः समाह्वानं विनैव प्राप्तुं शक्नुवन्ति। मन्त्रिणा बोधितं यत् ऋण प्रसार कार्यक्रमेण सर्वकारः पुनरावलोकनं कर्तुं शक्नोति यत् कल्याणकारी योजनाः सामान्य जनानां यथार्थतया लाभं कुर्वन्ति वा इति। भारतीय रिजर्व बैंकेन बैंक ऋणस्य क्षेत्रीय नियोजनस्य मासिक दत्तांशः प्रकाशितः। ह्यः प्रकाशिताः दत्तांशाः दर्शयन्ति यत् कृषिः तत्सम्बद्धानि च कार्याणि ऋणवृद्धिः च नैरन्तरं सुदृढा अभवन्। अस्मिन् वर्षे अगस्तमासे गतवर्षस्य सापेक्षे 17.7% यावत् वृद्धिः जाता। उद्योगानां ऋणमपि अस्मिन् समये प्रायः 10% वृद्धिः अभवत्। प्रमुखोद्योगेषु रसायनानां, रासायनिक पदार्थानां, खाद्य प्रसंस्करणस्य, ईंधनस्य आधारभूत संरचनायाः च ऋणमपि अधिकं जातम्। क्रिकेट क्रीडायां भारतेन बांग्लादेशस्य विरुद्धं द्वावपि क्रिकेट निकष स्पर्धा विजिता। अद्य अपराह्ने कानपुर नगरे द्वितीये निकष क्रीडायां भारतेन बांग्लादेशः 7 स्तोभैः पराजितम्। पेरू देशस्य लीमा नगरे प्रचल्यमाणायां ISSF इति अन्ताराष्ट्रिय लक्ष्य भेद स्पर्धा संघस्य कनिष्ठ विश्व प्रतिस्पर्धायां पुरुषाणां 10 मीटर परिमितायां एयर राइफल इत्यस्यां स्पर्धायां भारतस्य पार्थ राकेश माने इत्यनेन 2 स्वर्ण पदके समर्जिते। 10 मीटर परिमिते एयर राइफल इति निज उपलब्धि ग्रहणानन्तरं पार्थः अजय मलिक, अनुभव शॉ इत्युभाभ्यां सह मिलित्वा 10 मीटर एयर राइफल इति पुरुषाणां स्पर्धायाम् अन्यं स्वर्णपदकं सम्प्राप्तवान् इति वार्ताः।